श्री ललिता त्रिपुरसुन्दरी देवी अष्टोत्तर शतनामावली प्रारम्भम्। ॐ शिवशक्त्यै नमः। ॐ शङ्करवल्लभायै नमः। ॐ शिवं कर्यै नमः। ॐ शर्वाण्यै नमः। ॐ श्रीचक्रमध्यगायै नमः। ॐ श्रीललिता परमेश्वर्यै नमः। ॐ श्रीललिता त्रिपुरसुन्दर्यै नमः। ॐ ज्ञानशक्त्यै नमः। ॐ ज्ञानप्रियायै नमः। ॐ ज्ञानविज्ञानकारिण्यै नमः। ॐ ज्ञानेश्वर्यै नमः। ॐ जगन्मात्रि नमः। ॐ ज्ञानगम्यायै नमः। ॐ ज्ञानरूपिण्यै नमः। ॐ मूलाधारकनिलायै नमः। ॐ महाशक्त्यै नमः। ॐ महासरस्वतीप्रदायै नमः। ॐ महाकारुण्यदायै नमः। ॐ मङ्गलप्रदायै नमः। ॐ महास्वरूपिण्यै नमः। ॐ मीनाक्षे नमः। ॐ मोहनाशिनै नमः। ॐ माणिक्यरत्नाभरणायै नमः। ॐ मयूरकेतुजननै नमः। ॐ मलयाचलपुत्रिकायै नमः। ॐ मन्त्रतनवे नमः। ॐ महिषासुरमर्दिन्यै नमः। ॐ कामाक्षे नमः। ॐ कल्याणे नमः। ॐ कलमात्रे नमः। ॐ कविप्रियायै नमः। ॐ कलारूपायै नमः। ॐ कुलङ्गनायै नमः। ॐ कालरूपिण्यै नमः। ॐ करुणारूपिण्यै नमः। ॐ कात्यायिन्यै नमः। ॐ कालरात्र्यै नमः। ॐ कुष्ठरोगहरायै नमः। ॐ कलामालायै नमः। ॐ कपालिप्रीतिदायिन्यै नमः। ॐ बालायै नमः। ॐ बाणधारिण्यै नमः। ॐ बालादृत्यसमप्रभायै नमः। ॐ बिन्दुनिलयायै नमः। ॐ बिन्दुप्रियायै नमः। ॐ बिन्दुरूपायै नमः। ॐ ब्रह्मरूपिण्यै नमः। ॐ वनदुर्गायै नमः। ॐ वैष्णव्यै नमः। ॐ विजयायै नमः। ॐ वेदविद्यायै नमः। ॐ विद्याविद्यस्वरूपिण्यै नमः। ॐ विद्यातनवे नमः। ॐ विद्याधरायै नमः। ॐ विश्वमयै नमः। ॐ वेदमूर्त्यै नमः। ॐ वेदसारायै नमः। ॐ वाक्स्वरूपायै नमः। ॐ विश्वसाक्षिण्यै नमः। ॐ विज्ञानगणरूपिणै नमः। ॐ वागेश्वर्यै नमः। ॐ वाग्विभूतिदायिनै नमः। ॐ वाममार्गप्रवर्तिन्यै नमः। ॐ रक्षाकरै नमः। ॐ रम्यायै नमः। ॐ रमणीयायै नमः। ॐ राकुन्दुवदनायै नमः। ॐ राजराजनिवेदितायै नमः। ॐ रामायै नमः। ॐ राजराजेश्वर्यै नमः। ॐ राज्यलक्ष्मी नमः। ॐ दयाकरै नमः। ॐ दाक्षायिण्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ दुःखशमनायै नमः। ॐ देव्यै नमः। ॐ दुर्गायै नमः। ॐ दुष्टशमनै नमः। ॐ दुर्गादेव्यै नमः। ॐ दक्षायै नमः। ॐ दक्षिणामूर्तिरूपिण्यै नमः। ॐ नन्दिन्यै नमः। ॐ नन्दिसुतायै नमः। ॐ जयन्त्यै नमः। ॐ जयप्रदायै नमः। ॐ जातवेदसे नमः। ॐ जगत्प्रियायै नमः। ॐ अज्ञानध्वंसिनै नमः। ॐ योगनिद्रायै नमः। ॐ यक्षसेवितायै नमः। ॐ योगलक्ष्मे नमः। ॐ त्रिपुरेश्वर्यै नमः। ॐ त्रिमूर्त्यै नमः। ॐ तपस्विन्यै नमः। ॐ सत्यायै नमः। ॐ सर्वं दितायै नमः। ॐ सत्यप्रसादिनै नमः। ॐ सच्चिदानन्दरूपिण्यै नमः। ॐ सत्यै नमः। ॐ सामगानप्रियायै नमः। ॐ सर्वमङ्गलदायिन्यै नमः। ॐ सर्वशत्रुनिवारिण्यै नमः। ॐ सदाशिवमनोहरायै नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वशक्तिरूपिण्यै नमः। ॐ सरस्वत्यै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। इति श्री ललिता त्रिपुरसुन्दरी देवी अष्टोत्तर शतनामावली सम्पूर्णम्।